ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् अद्य कक्षायां सर्वेषां स्वागतम्। इतः प्राक् अस्माभिः किं किम् अधीतं तेषां संक्षिप्तपरिचयं कारयामि। संज्ञाप्रकरणस्य सम्यक्तया अध्ययनं कृत्वा तस्य उपयोगाय अस्माभिः सन्धिप्रकरणं सम्यक्तया अचसन्धेः हल्सन्धेः तथा विसर्गसन्धेः अपि अध्ययनं कृतं। ततः साक्षात् अधुना कारकप्रकरणे वयम् आगतवन्तः। कारकप्रकरणस्य तत्र केचन तथा सन्ति यैः कारकप्रकरणम् अधीतं वर्तते पूर्वमेव, किन्तु तस्य आपाततः ज्ञानं सर्वेषां कृते वर्तते। तस्य विशेषं लघुसिद्धान्तकौमुदी मध्ये कानिचन सूत्राणि सन्ति, 12-16 वा, तेषाम् अध्ययनं कदाचित् कृतः स्यात्। ततोपि सिद्धान्तकौमुदी मध्ये विचारः आधिक्येन दृश्यते इति कृत्वा सिद्धान्तकौमुदीतः कानिचन सूत्राणि अत्र अधीयन्ते। अस्तु, अष्टमे दिनाङ्के एव मया एकः कारकप्रकरणस्य नाम तत्र तु आपाततः एव आसीत् इति कृत्वा तत्र यत् पठितं ततः साक्षात् भिन्नः विषयः अधुना अस्मिन् कारके प्रकरणे पठिष्यते। पश्यामः, ये पठितवन्तः ते अवगच्छन्ति कथं भिन्नत्वं तत्र भवति इति कृत्वा। अस्तु, अहं स्लैड् शेर् करोमि। अद्य प्रथमायां कक्षायाम् अस्माभिः किं किम् अधीयते एतद् दृश्यते खलु, सर्वेषां कृते दृश्यते। आम्, अग्रे अद्य किं किं पठिष्यते, किं किं ज्ञास्यते अस्माभिः, तेषां विषये अहं किञ्चित् वदामि। अद्य वाक्यं नाम किम् इति एकः विषयः वर्तते। वाक्य इत्यस्य सेण्टेन्स् इत्यस्य कः अर्थः एक, कारकं नाम किम् इति अपरः विषयः, कति कारकाणि भवन्ति, ते कानि तानि कानि इति अपरः विषयः। विभक्तिः, विभक्ति अर्थप्रकरणं वर्तते। कारकं नाम किं, विभक्ति अर्थाः इति प्रकरणस्य नाम एव। कारकम् इति अपि वक्तुं शक्यते, विभक्ति अर्थः अपि। विभक्ति नाम किम् इति अपरः विषयः। यदा विभक्ति प्रयुज्यते तस्य प्रवृत्तौ कानि कानि निमित्तानि भवन्ति इति एकः अपरः विषयः। तिङन्त नाम क्रियापदं, किं नाम क्रियापदम् इति अपरः विषयः। तथा धातुः अर्थः इति अपरः विषयः। एतेषां सर्वेषां वयं संक्षेपेण विचारं कुर्मः, आधिक्येन न। एतेषां सर्वेषां विषयाणां क्रमेण अध्ययनम् अधुना अद्य करिष्यते। वाक्यं नाम किं, सर्वप्रथमं यदा भवन्तः शृण्वन्ति वाक्य इति नाम्ना किं भवतां मनसि आगच्छति, केचन जानन्ति वा? ये जानन्ति ते वक्तुम् अर्हन्ति। वाक्यम् इत्यस्य कः अर्थः? किं नाम वाक्यं, वदन्तु। Sentence is a collection of words and a kriya pada. Collection of words and kriya pada. Correct. योजनम पद एक पदस्य पद अन्वयानुसारं योजनम तस्य नाम वाक्यम्। एवं चेत् यदि तत्र अन्वयः नास्ति चेत् वाक्यं नास्ति वा? संबंध, अन्वयः इत्युक्ते सम्बन्धः, सम्बन्ध कर्ता कारक कर्म इत्यादि। एवं कारकसम्बन्धेन तद् वाक्यं वक्तुं भवति, भवितुम् अर्हति। आम्, अस्तु। कर्म कारकान्वितम् अथवा कारकसम्बन्धि वाक्यम् इति कृत्वा तत्र वाक्यं भवितुम् अर्हति। अस्तु,
हा अधुना यत् चला ते हा प्रष्टव्यः वा किमपि न न खलु अस्तु अधुना अहं तत्र वाक्यसम्बन्धी केचन विचाराः अत्र भवन्ति तेषां विषये विभिन्नानां शास्त्रकाराणां तत्र मतं भवति तेषां विषये चिन्तयामः एता मीरा भगिनी तत्र कोर्स् मध्ये आसीत् इति कृत्वा तया सा व्याख्या मनसि निधाय उत्तरं सा दत्तवती खलु तत्र पदसमूहः अपि स्यात् तत्र पुनः तिङ् नाम एक तिङ् अपि स्यात् क्रियापदम् अपि स्यात् इति कृत्वा तैः उत्तरं तत्र प्रदत्तम् अस्तु तेषाम् एव विचारः अधुना अत्र वदिष्यामि न्यायदर्शनं वर्तते न्यायदर्शनं तर्कसङ्ग्रहे वाक्यस्य डेफिनेशन् वदति न्यायदर्शनकारः पदसमूहः वाक्यं पदसमूहः अधुना पद संज्ञा केन सूत्रेण भवति तद् भवद्भिः ज्ञातव्यं भवद्भिः पठितं यैः पठितं ते वदन्तु पदसंज्ञा केन सूत्रेण भवति सुप्तिङ्गन्तं पदं सुबन्तं तस्य व्याख्याम् अहम् अत्र स्थापयामि सुप्तिङ्गन्तं पदं नाम किं सुप् अन्तं तिग् तिङ् अन्तं यः शब्दः तस्य नाम पद इति इदं सूत्रं यद् वर्तते लघुसिद्धान्तकौमुदौ अथवा अष्टाध्यायी मध्ये साक्षात् द्रष्टव्यं संज्ञासूत्रं वर्तते सुप्तिङ्गन्तं पदम् अनेन सूत्रेण किं क्रियते ये नाम पदानि सन्ति यानि नामपदानि तेषाम् अन्ते सुबन्तप्रत्ययाः योजनीयाः भवन्ति सु औजस् अम् औक्षस् टाभ्याम्भिस् इत्यादिकम् अस्तु तेन तत्र पदम् इति संज्ञा तस्य भवति केषां पदसंज्ञा नामपदानां पदसंज्ञा भवति कदा यदा ते सुबन्तेन सहिताः भवन्ति तदा अस्तु सः एकः प्रकारः तिङन्त नाम किं तीतः अन्ति सीथः थ मी वह मह इत्यादि प्रत्ययाः भवन्ति ते केषां कृते उपयुज्यन्ते तिङन्तप्रत्ययाः क्रियापदानां कृते चेत् गच्छति खादति पिबति इति क्रिया अन्वितं यत् पदं वर्तते तस्यापि पदसंज्ञा भवति सुप्तिङ्गन्तं पदं तस्मात् तस्य अन्ते तिङन्तप्रत्ययाः भवन्ति अधुना पदसंज्ञकाः शब्दद्विप्रकारकः शब्द नामपदं क्रियापदम् अधुना ते किं वदन्ति पदसमूहः वाक्यं यत्र पदानां समूहः अस्ति तद्वाक्यं केवलम् एवं लक्षणं क्रियते चेत् भवति वा वाक्यम् अहम् एकम् उदाहरणं स्थापयामि पश्यन्तु गौः अश्वः पुरुषः हस्ति इति अस्ति गौ इति अपि पदं सुबन्तं पदम् अश्व इति सुबन्तं पदं पुरुषः इति सुबन्तं पदं हस्ति इति सुबन्तं पदं पदसमूहः अस्ति बहूनां पदानाम् उपयोगः अत्रापि अस्ति किन्तु वाक्ये अस्ति वा एतत् तैः किं लक्षणं कृतं पदसमूहः वाक्यं पदानां समूहः अस्ति किन्तु वाक्यम् अस्ति वा नास्ति कस्मात् नास्ति बहूनां सुबन्तानां तत्र समूहः स्यात् किन्तु अस्माभिः कृते किम् आवश्यकं भवति एकतिङ् वाक्यं न्यूनातिन्यूनम् एकं क्रियापदं भवेत् शब्दसमूहः बहु स्यात् किन्तु तेषु शब्दसमूहेषु एकं किं स्यात् क्रियापदं स्यात् अहं संस्कृतभाषया वदामि सर्वैः अवगम्यते खलु हाँ चेत् समस्या नास्ति नो चेत् वदन्तु यदा न अवगम्यते तदा आङ्ग्लभाषया विवरणं करिष्यामि Thank you. Sometimes I don't understand the class. Whenever it is required, you just stop me there and you let me know. Okay? Yeah. आधिक्येन अहं संस्कृतम् एव योजयामि संस्कृतभाषाम् एव अनुप्रयुज्य ओके एकतिङ् वाक्यम् इति व्याख्या भाष्यकारानुसारं वर्तते भाष्यकारः वदति न्यूनातिन्यूनं भवन्तः एकं वाक्यम् एकं तिङ् नाम किं तिङन्तशब्दः क्रियापदं तत्र योजयन्तु विदाउट यूजिंग क्रियापद तिङन्तपदं you cannot make sentence हस्ति गो और पदानां समूह cannot be called वाक्यम
only namapadam cannot be called vakyam. At least one kriya padam there should be, tiganta padam there should be. That is the definition. So now this definition ekting vakyam with padasamuha we have to mix up. पदसमूहः स्यात् किन्तु तत्र एक्टिंग स्यात् इति अर्थः, तस्य अर्थः वाक्यम्. अधुना अनेन एव सर्वेषु वाक्येषु किं करणीयं, क्रियापदस्य अध्याहारः करणीयः. क्रियापदम् अध्याह्रियते नाम किं, यत्र यत्र पदानां समूहः भवति वाक्ये यदि तिगन्तप्रत्ययः न दत्तः चेत् किं करणीयः, तत्र धातोः अथवा क्रियापदस्य प्रयोगः कुर्मः. उदाहरणं, तत्र एकः प्रसिद्धः न्यायः, यस्मिन् वाक्ये क्रियापदं नास्ति तस्मिन् वाक्ये अस् भुवि प्रयुज्यते, अस् धातु प्रयुज्यते अथवा भू धातु प्रयुज्यते. उदाहरणार्थं वदामि, रामः गतवान् ततः अहम् अस्ति इत्यस्य गतवान् इति अनन्तरम् अहम् अस्ति इति शब्दप्रयोगं करिष्यामि. कस्मात्, तत्र क्रियापदं नास्ति. गतवान् इति अपि नामपदमेव, तस्य डिक्लेन्शन् इत्यादिकं सर्वं भवति. इति कृत्वा गतवान् अस्ति, रामः गतः अस्ति, I have to add asti word along with that. Yes, ji. What is adhyahriyate? It is included or it is taken. Like if there is no asti or bhu or any another kriya pada in sentence, so that time we have to take either as dhatu athva bhu dhatu. नाम किं, सर्वेषु वाक्येषु in all sentences there is a requirement of kriya pada. If we cannot find kriya pada in sentence, then we should do adhyahara of some kriya pada. Which kriya pada either we can use, like for example, Ramah bhojanam. Along with bhojanam, what is your intention? Whatever is your intention, like hey Ramah, hey Rama, bhavan bhojanam karotu. So karotu can be adhyarut. यदि अस्य वाक्यस्य अपरम् अर्थं बोधयामि, तत्र कश्चन मम द्वारे आगच्छति, मम गृहे कश्चन अपरः अपि व्यक्ति अस्ति, अहं दृष्टवान् द्वारे कश्चन आगच्छन् अस्ति इति कृत्वा अहं वदिष्यामि, हे महोदय तद्द्वारम् either पिधाय or उद्घाटय. So dwaram, when I say dwaram, so he understands that he is either asking to open it or close it. So merely whenever some guest comes, we should open it, right? So he will understand. If I say only dwaram, he will understand, oh, he wants to open it. By using only dwaram shabda, he is taking meaning of opening that door. So that opening part is adhyarut. Okay? अध्यारत करना मतलब क्या, समझ लेना, अनुवृत्ति ले लेना, ऐसा अर्थ कर देंगे हम. ठीक है, ओके. तो अभी वाक्य का और एक लक्षण करते हैं. कारकान्विता क्रिया वाक्यम महत्वपूर्णम. अधुना अनेन एव अस्माकं कारक प्रकरणस्य प्रवेशः भविष्यति. कारक अन्विता या क्रिया भवति तस्य वाक्यम इति अर्थः. क्रिया भवेत्, किन्तु कीदृशी क्रिया, कारकेन संबन्धिता. यद् उत्तरं दत्तमासीत् तस्य एव अहं कारकान्विता कृत्वा तस्य उपयोगः कृतवान्. कारक अन्विता, कारकेन अन्विता या क्रिया भवति तद् वाक्यशब्देन लक्ष्यते. अधुना एतत् सर्वं स्पष्टम्. अत्र किमपि प्रष्टव्यं नास्ति चेत् अग्रे सरामि. अधुना कारक अन्वितम इति पदम् आगतं. कारक अन्विता क्रिया. किन्तु किं नाम कारकम्? कारकं नाम किं? कारकस्य बह्व्यः व्याख्याः सन्ति. तस्य विचारम् अधुना कुर्मः. क्रिया अन्वयी कारकम्. क्रिया अन्वयी कारकम् means what? Karaka is that which is associated with action. क्रिया अन्वयी. अन्वयी इत्यस्य अर्थः स्वीकर्तव्यः संबंधः. क्रियया संबंधः कारकम् इति.
पश्यन्तु, अनेन इतोपि स्पष्टता आगमिष्यति। वाक्ये क्रियया सह यत् अन्वयं प्राप्नोति नाम किं, सम्बन्धं प्राप्नोति, तत् कारकसंज्ञया अभिधीयते। वाक्येन एकम् उदाहरणं वदामि। रामः गां ददाति। अत्र क्रिया, अस्मिन् वाक्ये क्रिया का ददाति, दानक्रिया वर्तते। तस्य दानक्रियया सह राम इति पदस्य किम् अस्ति, सम्बन्धः अस्ति। इति कृत्वा सम्बन्धत्वात् अन्वयात् रामः कारकं भवति। तथा गाम् इति अपि कारकं भवति। कस्मात्, दानक्रियायाः तत्र सम्बन्धः वर्तते। गाम् इति पदं दानक्रियायाः कृते कर्मकारकं भवति। कथं भवति तस्य विस्तारः इतोपि करिष्यते। यथा यथा पश्यन्तु, अद्य प्रथमा कक्षा, अद्य इंट्रोडक्शन एव। कदाचित् अद्य क्लिष्टता अनुभूयते सर्वैः, किन्तु यदा यदा विषयः अग्रे अग्रे सरति तदा अतीव सरलः विषयः, कारकप्रकरणं नाम अतीव सरलं, किन्तु तत्र प्रथमं यत् सूत्रं वर्तते तदेव क्लिष्टं, तद्विहाय सर्वं सरलं सरलम् एव। भवन्तः तस्य अनुभवं करिष्यन्ति एव। पश्यन्तु, क्रियाजनकं कारकम् इति अपरा व्याख्या, करोति इति कारकम् इति अपि अपरा व्याख्या। सरलं वर्तते, या क्रियां जनयति तत् कारकम्, अथवा करोति इति कारकं, that which makes the action happen, that is called कारकम्। अस्य प्रत्येकस्य उदाहरणं वयं पठिष्यामः एव। पश्यन्तु, एकस्मिन् एव स्लाइड् मध्ये अहं स्थापयामि। पाचकः पचति। अत्र कुक् इज असोसिएटेड विथ कुकिंग क्रिया। पचति इति क्रिया अस्ति, पचन इति क्रियया पाचकः किम् अस्ति, अन्वितः अस्ति, संबंध तस्य वर्तते क्रियया सह, इति कृत्वा तत् कारकम् इति। अस्तु, अन्यद् उदाहरणं, गां स्पृशति। अत्र that gam padam is involved in the action of being touched, isn't it? So cow is being touched. So now that cow padam, that gam padam is becoming object of touching. That's how that becomes कारकम। गाम इति पदम अपि कारकम। किम कारकम भवति तस्य कृते तु सूत्राणि एव भविष्यन्ति, कर्मकारकं वा, करणकारकं वा, कर्तृकारकं वा इति। अन्यद् उदाहरणं, बाणेन हन्ति। रामः रावणं बाणेन हन्ति। अत्र बाण इति पदमपि क्रियया सह साक्षात् अन्वयम् आपद्यते, तस्य साक्षात् सम्बन्धः वर्तते। कस्मात्, एरो इज इन्वॉल्व्ड as being the instrument of killing. So क्रिया वर्तते तत्र, रामस्य अपि तत्र क्रियया अन्वयः अस्ति कर्तृरूपेण, रावणम् इत्यस्य अपि क्रियया सह, हन्ति इति क्रियया सह अन्वयः अस्ति as being कर्म, object of that killing kriya. Even bana has direct connection with kriya, hanana kriya. So that's how bana also becomes karakam. Which karakam? There would be sutra for that. Each sutra we are going to study. Now let me not go into that. Brahmanaya dadati. Dadati. So now here Brahmana is also involved as being the receiver of action. So that's how that Brahmana padam will be known as Sampradana Karakam. Similarly, Prasadat patati. महल से पड़ता है। ये बच्चा है या राजपुरुष है, राजपुरुष नहीं ले सकते, कोई सैनिक पतति इति वदामः, किमर्थं राजपुरुषस्य अपमानः। ठीक है, प्रसादात् पतति। अधुना तत्र विश्लेषः अथवा अपायः वर्तते, नाम किं, सेपरेशन वर्तते। अधुना that prasad is also involved in patana kriya. Why? Because there is a separation from prasad. Now that prasad padam also will get apadana karakam iti saujna. Karaka saujna it will get, and it will be known as apadana. That's it. Asane upavishati. Asane upavishati. Atra asana iti padam पुनः उपवेशण क्रियया सह अन्वितं वर्तते।
that asanam is involved as being adhara, locus for sitting kriya. Right? That's how that asanam also get karaka saudhnya, adhikarana karaka. Is there any doubt regarding this? Very simple, right? आगे जाओ. सो क्रियान्वयी कारकम तस्य व्याख्या अस्माभिः पठिता. तस्य उदाहरणेन अहम् अन्वयम् अपि दर्शितवान्. अस्तु, अधुना पश्यन्तु. एकं वाक्यम् अस्माभिः बहुवारं श्रुतं, ददाति इति क्रियापदं वर्तते. ददाति क्रियया सह सर्वेषां कारकाणाम् अभ्यासं वयं कुर्मः. कति कारकाणि सन्ति वयं पठिष्यामः एव, किन्तु एकम् उदाहरणं भवन्तः मनसि स्थापयन्तु. रामः ददाति. अत्र राम इज बीइंग इन्वॉल्व्ड एज कर्ता ऑफ ददाति क्रिया. So now that Rama padam will get karaka संज्ञा. And which karakam? Because he is a swatantra for doing action dadati, he will be known as karta, swatantra karta iti sutrena tatra कर्तृपदम कर्तृसंज्ञां सह लभते. अस्तु, सः किं ददाति इति प्रश्नश्चेत् सः रामः गां ददाति. Now that cow also is involved in dadati kriya. That's why cow padam, that gam padam will get karma saudhnya. Karaka saudhnya it will get because it is ishtatama, ipsitatama. That's why that will be known as karma karakam. Okay. Now hastena dadati. Hasta is also being involved. पृच्छतु. What is ipsita padam? ipsita नाम बहुत इच्छा होना, बहुत इष्ट जो है उसको ईप्सिततम बोलते हैं, है ना. मोस्ट डिजायर्ड, मोस्ट डिजायर्ड. ओके. अनदर एग्जांपल आई हैड गिवन, डू यू रिमेंबर? सह, no, I don't think I have. ग्रामं गच्छन् तृणं स्पृशति इति वाक्यं. रामः ग्रामं गच्छन् तृणं स्पृशति. अत्र ग्रामम् इत्यस्यापि कर्मसंज्ञा, तृणम् इत्यस्यापि कर्मसंज्ञा. किन्तु तत्र ईप्सिततमं किं वर्तते? मोस्ट डिजायर किं वर्तते? तृणस्पृशनं वर्तते उत ग्रामगमनं वर्तते? ग्रामगमनं. यतोहि सः ग्रामं गन्तुम् इच्छति, तस्य मुख्य प्रयोजनं वर्तते. इति कृत्वा तत्र ईप्सिततम क्रिया या वर्तते तस्य कर्म संज्ञा भवति. तृणं स्पृशति, that just happens while going. We never be like a, you know, calm and कुछ करते नहीं. ऐसा कभी होता है नहीं, कुछ ना कुछ चलता ही रहता है हमारा. हाथ से कुछ ना कुछ करते रहेंगे, पैरों से यहाँ वहां, तो वो तो अनिप्सित क्रिया है, बिना कुछ इच्छा किए भी हो जाती है ना. इसलिए जो ईप्सिततम है उसकी कर्म संज्ञा हो जाएगी. ठीक है. अभी पुनः तृतीयं कारकम अस्ति करण कारकम. रामः गाम ददाति हस्तेन, अथवा रामः हस्तेन गाम ददाति. हस्त is being involved in dana kriya. That's how that will be known as karakam. But which karakam? Then karana karakam. Sadakatamam karanam. Kriya siddhau yat sadakatamam vartate. Sadakatamam नाम किम? That is which most useful. That becomes karanam. We'll see those definition in detail. Okay. Next. ददाति. कस्मै ददाति रामः इति चेत् ब्राह्मणाय ददाति. ब्राह्मणाय ददाति. Brahmana is also being involved. That's why it will get karaka saudhnya. Which karakam? Sampradana karakam. Karmana dana karmana yam abhipraiti. So if Rama is involving Brahman into dana kriya, that Brahmana will be known as sampradana. So we'll see that definition also. Kasmat sthanat dadati, goshthat dadati. That goshtha, that goshala, also being involved with dadati kriya. That's how that goshtha padam will get karaka saudhnya. Right? And it will be known as apadana, because separation, cow will be separated from that place. It will get apadana saudhnya. Okay? And nadi tate, where he is standing, either on Sharayu Nadi
or Ganga Nadi, wait, whatever you want. But Nadi Tate or any another place we can take. Nothing to worry about whether he is standing on Nadi or not. You can take any, just for example, Nadi Tate. Now that Tatam also is involved with Dadati Kriya. Why? Because it is Adhar for that Kriya happening, right? That Dadati Kriya is happening and Adhar for that Dadati Kriya is Nadi Tata. So that's why if there is a sambandha with Kriya Pada, if Padam is getting involved with Kriya Pada, that will be known as Karakam. Okay, itna clear hai? If something, if Padam, if word is getting involved with action, that will be known as Karakam. So all these padas getting involved with Dadati Kriya directly. Now let me introduce another one. Dasharathasya. Now this Dasharathasya and Dadati, is there any sambandha with Dadati? Dasharathasya Dadati iti vakyam kadapi na vadam. Dasharathasya kah Dadati चेत दशरथस्य तथा रामस्य तत्र संबंधः वर्तते, जन्यजनकः संबंधः अथवा पिता पुत्र संबंध इति सिंपल भाषा सामान्य भाषया. पिता कः दशरथः, पुत्र कः रामः. दशरथस्य तथा पुत्रस्य संबंधः वर्तते. दशरथस्य अपि क्रियापदेन सह संबंधः अस्ति किन्तु साक्षात् नास्ति इति कृत्वा तस्य कारकसंज्ञा न इति स्पष्टं वा? दशरथ भी क्रिया के साथ, दशरथ जी भी क्रिया के साथ इन्वॉल्व है लेकिन साक्षात नहीं, अपने पुत्र के द्वारा इन्वॉल्व हुए हैं, है कि नहीं? पुत्र के साथ उनका संबंध है. तो जिनका जिनका क्रियापद के साथ साक्षात संबंध हो उनको ही हम कारक बोलेंगे. इतना क्लियर है तुम्हें? अभी उनके इंग्लिश में नाम दे देता हूं. कति कारकाणि सन्ति? तो बोलते कर्ता कर्म करणञ्च संप्रदानम तथैव च अपादानम अधिकरणम इत्याहुः कारकानि षट् कारकानि भवन्ति. कर्ता कारकम, कर्म कारकम, करण कारकम, संप्रदान कारकम, अपादान कारकम, अधिकरण कारकम इति कारकानि षट् भवन्ति. तेषां कर्ता इत्यस्य डूअर और सब्जेक्ट ऑफ एक्शन, कर्म ऑब्जेक्ट ऑफ एक्शन, करणम इंस्ट्रूमेंट ऑफ एक्शन, संप्रदानम रिसिपिएंट और रिसीवर ऑफ एक्शन, अपादानम origin अथवा place of separation we can say, अधिकरणम नाम locus of action. This is very simple, you know already. So let me move to next slide. Is that clear, right? Shall I move? Okay, next. अधुना अग्रिमः विषयः उदाहरणेन एव बोधयामि. पश्यन्तु, कर्ता इति सर्वदा प्रथमान्त एव न भवति. पश्यन्तु, अहम् उदाहरणानि ददामि. रामः खादति, सूर्यः प्रकाशते, सीता गच्छति, अहम् आगच्छामि, त्वया गम्यते, भक्तेन देवः पूज्यते. अत्र रामः, सूर्यः, सीता, अहम् इति कस्यां विभक्तौ रूपाणि भवन्ति? प्रथमा विभक्ति. त्वया, भक्तेन इति तृतीया. हाँ, पश्यन्तु, एतेषु वाक्येषु कर्ता कुत्रचित् प्रथमा विभक्तौ अपि आगच्छति, कुत्रचित् तृतीया विभक्तौ अपि आगच्छति. पश्यन्तु, तत्र कर्तृपदस्य प्रथमा एव भवति इति नियमः विभक्ति अनुसारं भवति. अस्तु, 10 निमेषाः एव अवशिष्टाः. अहं किञ्चित् वेगेन गच्छामि. सर्वदा प्रथमा एव, कर्तृपदस्य सर्वदा प्रथमा एव भवति इति नियमः न. तथा तस्य तृतीया अपि भवति, तस्य कृते विशिष्टः कर्तृकरणे तृतीया इति नियमः भवति. तस्य अध्ययनं करिष्यते अग्रे गत्वा, तस्य विचार. फलम् इति पदस्य सर्वदा द्वितीया एव न भवति. अयमपि अपरः विषयः. उदाहरणं पश्यन्तु. रामः फलं खादति, सीता वनं गच्छति, पाचकः तण्डुलान् पचति, तेन पाठः पठ्यते, त्वया देवः दृश्यते, मया मंत्राः उच्यन्ते. वनं तण्डुलान् इत्यादिकं द्वितीयान्त रूपं कर्मपदम् अस्ति किन्तु तस्य द्वितीया विभक्ति अस्ति. पाठः, देवः, मंत्राः इति कर्मपदम् अस्ति एव, अत्रापि कर्मपदं किन्तु तस्य प्रथमा विभक्ति. तत्सर्वं केन अनुसारेण भवति? तत्र विभक्ति अर्थ अनुसारेण तत्र कारकस्य परिवर्तनं जायते. कारके
विभक्ति अनुप्रयुज्यते। पश्यामः कथम्। अस्य विषयस्य अवगमनं यदा वयं सूत्रार्थान् पठिष्यामः तदा एव भविष्यति। तत्र अनभिहितः तथा अभिहितः इति शब्द प्रयुज्यते सूत्रे। यदि कर्ता अभिहितः अस्ति, यदि अनभिहितः अस्ति, अभिहितः अस्ति चेत् प्रथमा, अनभिहितः अस्ति चेत् तृतीया इत्यादिकं सर्वम् उच्यते अग्रे सूत्रेण। यदा यदा सूत्रम् आगच्छति तदा स्पष्टीकरिष्यामि। अस्तु, विभक्ति नाम किम्? विभक्ति इति शब्दं शृण्मः चेत् किम् आगच्छति मनसि? केसेस् in English, all 7 cases. But Panini mate interesting thing is, Panini ekam sutram rachayati vibhaktischa. Vibhaktischa iti sutram vibhakti संज्ञां करोति। कस्य कस्य विभक्ति संज्ञा भवति इति चेत् सुप् तिङ्गौ विभक्ति संज्ञौ स्तः। सुप् इत्येषां प्रत्ययानां विभक्ति संज्ञा भवति, तिङ् इति प्रत्ययानाम् अपि विभक्ति संज्ञा भवति। Su aujas iti 21 pratyas are there, right? To make Ramah Ramu Ramaha Ramam Ramu Raman. To make this kind of forms, there are 21 pratyas. So these are known as sup. And if we want to make karoti athva bhavati bhavatah bhavanti bhavasi ityadi kriya padam, there are again 18 pratyas. They are known as ting pratyaya. All of them, subanta pratyaya and tiganta pratyaya, are known as vibhakti. Okay, means what? ते यस्य अन्ते भवन्ति, यस्य पदस्य अन्ते भवन्ति, ते विभक्ति संज्ञकाः भवन्ति। राम इत्यस्य अपि विभक्ति संज्ञा, रामम इत्यस्य अपि विभक्ति संज्ञा। पश्यन्तु अधुना। But mainly ting vibhakti is most famous. So we'll see regarding this. Ting iti शब्देन किं ज्ञायते? पुरुषः इति वैयाकरण सम्मतः प्रयोगः। अस्य विषये चिन्ता मास्तु। अनेन विषयेन इतोपि स्पष्टता आगमिष्यति। विभक्तिश्च इति सूत्रं किं वदति? सुप्रत्ययानां विभक्ति संज्ञा भवति चेत् सुप्रत्ययाः के अत्र लिखामि? सु औजस्, अम् औक्षस्, टाभ्याम्भिस्, ङेभ्याम्भ्यस्, ङसिभ्याम्भ्यस्, ङस् ओस्, आम्, ङि ओस्, सुप् एते सर्वेपि सुबन्त प्रत्ययाः, सुप्रत्ययाः सन्ति। ते शब्देन नामपदेन सह प्रयुज्यन्ते चेत् नामपदं यदि तत्र सु औजस् इति प्रत्ययः उपयुक्तः आसीत् चेत् तस्य नामपदस्य का संज्ञा भविष्यति? का विभक्तिः भविष्यति? प्रथमा विभक्ति। यदि अम् औक्षस् इति प्रत्ययः यदि नामपदेन, यथा रामं रामौ रामः इति रूपं यदि अस्ति चेत् तत् द्वितीयान्तम्। पश्यतु कथम् अस्ति। विभक्ति संज्ञा कृता सुबन्तानां। यदि सुबन्त प्रत्ययाः ऐड् क्रियन्ते तदेव तेषां राम इति शब्दस्य प्रथमा विभक्ति, रामम् इत्यस्य द्वितीया, रामेण इत्यस्य तृतीया इति अवगन्तव्यम्। एतत् स्पष्टम्? अत्र यदि सन्देहः संशयः अस्ति चेत् पृच्छन्तु। विभक्तौ एव वयं भवामः। अस्तु, पश्यन्तु अधुना पुनः किञ्चित् आङ्ग्लभाषायां लिखामि। सु औजस् इत्यादि एकमेकं त्रिकं वर्तते। एकं त्रिकं वर्तते नाम 1 2 3 इति कृत्वा 1 त्रिकं, द्वितीयं त्रिकं, तृतीयं त्रिकम्। सु औजस् इत्यादीनां त्रिकाणां प्रथमादयः, प्रथम द्वितीया तृतीया सप्तम्यान्ताः इति प्राचां व्यवहारः। प्रथमा विभक्ति, द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी इति व्यवहारः कैः क्रियते? पाणिनिना न क्रियते। पाणिनेः प्राक् ये आचार्याः अभवन् तैः एतादृशः व्यवहारः कृतः। तया एव सह एव व्यवहारः अस्माभिः अपि अवलम्ब्यते। हम भी वही बोलते हैं, प्रथमा ही बोलते, द्वितीय ही बोलते जो पूर्व के आचार्य बोलते थे। लेकिन वो कहाँ से आया? तो बोलते पाणिनि जी ने ये वाला नई पद्धति नहीं लाई, प्रथमा द्वितीय वाली, ये पूर्व से ही थे। ठीक है, तो सु औजस इज कॉल्ड एज फर्स्ट केस। अम औक्षस इति अगेन ईडी प्रत्यय आई डिडंट यूज, is called, okay, second vibhakti can be changed there, typos are there, okay. This way you have to understand all vibhaktis. So now we have seen vakyam, कारकान्वयी अथवा क्रियान्वयी, कारकम, कारकम भी हमने पढ़ लिया। कारक के बाद मैंने इंट्रोड्यूस करवाया विभक्ति। विभक्ति किनको बोलते हैं? जिनके अंत में ये प्रत्यय आ जाते हैं ना, उस पद को हम विभक्ति कहेंगे। ठीक है, विभक्ति क्लियर है? अभी थोड़ा और आगे जाते हैं।
अभी विभक्ति प्रयुक्त प्रवृत्तौ निमित्तानि आवश्यकानि भवन्ति। ये विभक्ति प्रथमा कब यूज करनी है, द्वितीया कब यूज करनी है, व्हेन वी शैल यूज तृतीया, चतुर्थी, पंचमी, षष्ठी, देयर आर सम निमित्त, सम रीजन्स। फर्स्ट मेन इंपॉर्टेंट रीजन इज कारकम। ओके, कारकेन विभक्तीनां प्रवृत्तो बहूनि निमित्तानि भवितुम् अर्हन्ति, तत्र पञ्चनिमित्तानि भवन्ति। कारकम्, उपपदं, यदि कश्चन विशिष्टः, यथा मया उक्तमासीत् नमः इति शब्दस्य प्रयोगः क्रियते, नम इति उपपदं, तेन सह सर्वदा का विभक्ति प्रयुज्यते, नमः इति पदेन सह तृतीया, खलु? चतुर्थी प्रयुज्यते, हाँ, चतुर्थी इति प्रयुज्यते। कस्मात्? तद् निमित्तं भवति विभक्ति प्रवृत्तौ। कथं भवति तस्य विचारः कुर्मः। तदेकं निमित्तं, तथैव कारकमपि निमित्तं भवति। पश्यन्तु कथं। विभक्ति इज डिफरेंट फ्रॉम कारक। देयर इज अ डिफरेंस बिटवीन कारक एंड विभक्ति, and vibhakti is assigned to the word based on several things. What are those things? Let's see. Karakam. Karakam puraskritya vibhakti hi pravartate. Karakam becomes one of the nimitta for using particular karaka. Okay, sorry, vibhakti. Karaka becomes like a example. Ramah phalam khadati. Why should we use phalam? Why should we use dvitiya vibhakti with phalam? There is a nimitta karaka nimittam. Karakam says ipsitatamam karma, कर्मणि द्वितीया। जो बहुत इप्सित मोस्ट डिजायर है वो हमेशा कर्म नाम से जाना जाएगा, वो हो गया कारक। अभी उस कारक को दिखाने के लिए हमेशा हमें कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्ति प्रयोक्तव्या, हम द्वितीया विभक्ति का यूज करेंगे। तो कारक बिकम्स निमित्तम टू शो विभक्ति, क्षम्यता, विभक्ति टू डिनोट विभक्ति, टू डिनोट कारकम वी शुड यूज विभक्ति, राइट? प्रथमा विभक्ति, द्वितीय विभक्ति, तृतीय विभक्ति। तो वन ऑफ द निमित्त फॉर कारक प्रवृत्ति इज विभक्ति प्रवृत्ति इज निमित्तम। ये शब्द थोड़े से मैंने यहां वहां हो गए मेरे से, सॉरी। वन ऑफ द निमित्त फॉर विभक्ति प्रवृत्ति इज कारकम। विभक्ति के प्रवृत्ति के लिए कारक बहुत इंपॉर्टेंट है, ठीक है? सो बेस्ड ऑन कारक केसेस आर असाइन। कारक के अनुसार ही आपको केसेस असाइन करने। कभी कभी ये देखो, इसी बेस इसी रूल के अनुसार आप कर्ता की तृतीया भी करेंगे, कर्ता की प्रथमा भी करेंगे। ये देखते हैं जब आएगा तब, ठीक है? रामः वनं गच्छति, अत्र कर्म कारक निमित्तेन तस्य वन इति पदस्य का भवति द्वितीया विभक्ति, केन? कर्मणि द्वितीया इति सूत्रेण। वृक्षात् पर्णं पतति, तत्र वृक्षात् इत्यस्य पंचमी भवति, कस्मात्? अपादान निमित्तेन। तो एक कारक है, अपादान कारक है, कर्म कारक है, उस कारक के योग में हम कौन सी विभक्ति असाइन करेंगे वो डिपेंड करता है। इतना क्लियर है? तो जिसके लिए कारक इन्वॉल्व होता है ना, उसको बोलेंगे कारक विभक्ति। विभक्ति के प्रवृत्ति के लिए यदि कारक इन्वॉल्व हो रहा है तो उसको कारक विभक्ति बोलेंगे। यदि विभक्ति के प्रवृत्ति के लिए कोई शब्द या पद प्रवृत्त निमित्त बन रहा है, रीजन बन रहा है, तो उसको बोलेंगे उपपद विभक्ति। और वैसे भी ये हो गया एक रीजन कारकम, दूसरा हो जाएगा उपपद रीजन, और बहुत सारे हैं। अभी तो समय समाप्त है तो यहाँ रुकते हम।